नवरात्रियं ಮೊದಲನೇ ಅವತಾರ ಶೈಲಪುತ್ರೀಯ ಶತನಾಮಾವಳಿ ಅಷ್ಟೋತ್ತರ ಓಂ ಶೈಲಾಯೈ ನಮಃ ಓಂ ಶೈಲಪುತ್ರಾಯೈ ನಮಃ ಓಂ ಶೈವಲ್ಯನಾಯ ನಮಃ ಓಂ ಶೈಲಜಾಯೈ ನಮಃ ॐ शैलवासिन्याय नमः ॐ शनित्राय नमः ॐ शूलिन्याय नमः ॐ शीतालामृतवाहिनाय नमः ॐ शोभावत्याय नमः ॐ शिलावत् य नमः ॐ शत्रुघ्नाय नमः ॐ शिष्टाय नमः ॐ शरजन्मप्रसुव्याय नमः ॐ शत्रुहाय नमः ॐ शक्ताय नमः ॐ शशाङ्कविमलाय नमः ॐ ॐ शिवरूपिण्याय नमः ॐ शिमातृत्ताय नमः ॐ शिवताय नमः ॐ शिवायै नमः ॐ शिवरुदासनाय नमः ॐ शुक्लाम्बराय नमः ॐ शीतलायै नमः ॐ शिलालै नमः ॐ नमः ॐ शिशुप्रियायै नमः ॐ शितिकण्ठप्रियाय नमः ॐ शानत्तायै नमः ॐ शाश्वतायै नमः ॐ शमुब्धवनिताय नमः ॐ शामब्धवै नमः ॐ शात्रवनशिनै नमः ॐ शनक्तै नमः ॐ शत्रुप्रदायै नमः ॐ शतध्रुतिस्तुताय नमः ॐ शालिन्यायै नमः ॐ शालिशोभाढ्याय नमः ॐ शिखिवाहनगर्भवृत्याय नमः ॐ शंसनीयचरित्राय नमः ॐ शातीते शेषपातकायै नमः ॐ शमन्यायै नमः ॐ श्वेतवर्णायै नमः ॐ शकायर्य नमः ॐ शिवभाषिण्यायै नमः ॐ श्यामयरूपै नमः ॐ शक्तिरूपै नमः ॐ शक्तिबििन्दुनिवासाय नमः ॐ श्यामलायै नमः ॐ शमस्व सुसन्तायै नमः ॐ शमायै नमः ॐ शमनमार्गज्ञायै नमः ॐ शितिकण्ठमहाप्रियायै नमः ॐ शुचै नमः ॐ शिचिैर्यै नमः ॐ शेषायै नमः ॐ शर्वारर्यै शबरीप्रीताय नमः ॐ शै नमः ॐ शयनप्रियायै नमः ॐ शत्रुसममोहिनै नमः ॐ शत्रुबुद्धिज्ञायै नमः ॐ शत्रुघातिनै नमः ॐ शारदाम्बै नमः ॐ शारिङ्गिणै नमः ॐ शिवप्रियायै नमः ॐ शिष्टाय नमः ॐ शिष्टाचारानुमोदिन नमः ॐ शीघ्रायै नमः ॐ शीतालय नमः ॐ शितगपुष्पादिमण्डितायै नमः ॐ शुभान्वितज नैर्लभावै नमः ॐ शुनाशिरादिसेवितायै नमः ॐ शूलिन्यायै नमः ॐ शूलागृकोद्भजाय नमः ॐ शूलादिहरवारिणै नमः ॐ शृङ्गारञ्जिताङ्काय नमः ॐ शृङ्गारप्रियनिमग्नकाय नमः ॐ कायै नमः ॐ शोमोहिनिवारिण्याय नमः ॐ शौरिमायै नमः ॐ शौनकादिमुनिस्थाय नमः ॐ शमनुसप्रियायै नमः ॐ शङ्करै नमः ॐ शंवर्धितनय नमः ॐ शेषरूपायै नमः ॐ पूजितायै नमः ॐ शोभानायै नमः ॐ शेषशायी शेषपदोद्भवाय नमः ॐ श्रीनिवासश्रुतै नमः ॐ श्रीमत्तै नमः ॐ श्रियायै नमः ॐ शुभरुतायै नमः ॐ शुद्धविद्यायै नमः ॐ शुभावर्तय नमः ॐ श्रुतानन्दत्वायै नमः ॐ श्रुतिस्मृतायै नमः ॐ शिवेतारज्ञायै नमः ॐ शबय्यायै नमः ॐ शतद्रुकाय नमः ॐ शक्तिहस्तायै नमः शाकम्भराय नमः ॐ शृङ्खलायै नमः ॐ शतपत्रिकायै नमः ॐ शोषितशेषकिल्बायै नमः ॐ शरण्यायै नमः ॐ शभरीरूपधारिण्याय नमो नमः इति श्री श्री

ಕೇಳಿದ್ರಲ್ಲ ಇದು ನವರಾತ್ರಿಯ ಒಂದನೇ ದಿನದ ಶೈಲಪುತ್ರಿಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ನಾನು ಮತ್ತೆ ಮುಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ಬ್ರಹ್ಮಚಾರಿ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯೊಂದಿಗೆ ನಿಮ್ಮ ಜೊತೆ ಸಿಗ್ತೀನಿ ಒಂಬತ್ತು ದಿನದ ಒಂಬತ್ತು ದೇ ದೇವಿಯ ಶತನಾಮಾವಳಿ ಅಷ್ಟೋತ್ತರ ಹೇಳಬೇಕು ಅನ್ಕೊಂಡಿದ್ದೀನಿ ಏನಾದರೂ ತಪ್ಪಿದ್ದಲ್ಲಿ ಕ್ಷಮಿಸಿ ಮತ್ತೆ ಏನಾದರೂ ಕೇಳಬೇಕಂದ್ರೆ ಕಮೆಂಟ್ ಮುಖಾಂತರ ತಿಳಿಸಿ ಇಲ್ಲಿಗೆ ನನ್ನ ವಿಡಿಯೋ ಮುಗಿಸ್ತಾ ಇದ್ದೀನಿ ನನ್ನ ವಿಡಿಯೋ ಪೂರ್ತಿ ನೋಡಿದವ್ರಿಗೆಲ್ಲ ಧನ್ಯವಾದಗಳನ್ನು ಹೇಳ್ತಾ ಎಲ್ಲರಿಗೂ ನವರಾತ್ರಿ ಹಬ್ಬದ ಶುಭಾಶಯಗಳನ್ನು ಹೇಳ್ತಾ ಇಲ್ಲಿಗೆ ಈ ವಿಡಿಯೋ ಮುಗಿಸ್ತಾ ಇದ್ದೀನಿ ಥ್ಯಾಂಕ್ ಯು ಎಲ್ಲರೂ ಪೂರ್ತಿ ನೋಡಿ ಸ್ಕೀಪ್ ಮಾಡೋಕ್ಕೆ ಹೋಗಬೇಡಿ ಎಲ್ಲರಿಗೂ ದೇವಿ ಒಳ್ಳೆಯದನ್ನು ಮಾಡಲಿ ಅಂತ ಈ ವಿಡಿಯೋ ಮುಗಿಸ್ತಾ ಇದ್ದೀನಿ ಧನ್ಯವಾದಗಳು ಫ್ರೆಂಡ್ಸ್ ಬಾಯ್ ಬಾಯ್